आचार्य जी हाथ में पुष्प लेकर के सर्वप्रथम गणेश भगवान का, भगवान विष्णु जी का ध्यान करें। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान्। सिद्ध बुद्ध सक्त सहिताय श्री मन महागणाधिपतये नमः। हाथ में पुष्प लेकर के गुरुदेव भगवान का ध्यान करें। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा। ध्यानमूलं गुरुमूर्तिं पूजामूलं गुरुपदं श्री गुरुचरणकमलेभ्यो नमः। ध्यानार्थे पुष्पाणि समर्पयामि। हाथ में पुनः पुष्प लेकर के भगवान विष्णु जी का ध्यान करें। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं ओम विष्णवे नमः, विष्णवे नमः, महाप्रविष्णवे नमः। ध्यानार्थे पुष्पाणि समर्पयामि। हाथ में पुनः पुष्प लेकर के स्वस्ति वाचन का पाठ करेंगे। हरि ओम स्वस्ति न इंद्रो वृद्धसर्वा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः अयः पृथिव्यां वयो गरे गुभयो दिव्यन्तरिक्षे वयोधाः विष्णुरराटमसि विष्णोः स्पत्रेशो विष्णोः शिवरसि विष्णो ध्रुवोऽसि वैष्णवमसि अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो वरुणो देवता द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु। ओम सिद्ध बुद्ध सक्त सहिताय श्रीमन्महागणाधिपतये नमः। बाएं हाथ में अक्षत लेने के बाद नमा नमा कहते हुए प्रभु के पास छोड़ेंगे। ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्याम नमः। ओम उमामहेश्वराभ्याम नमः। ओम वाणे हिरण्यगर्भाभ्याम नमः। ओम सजे पुरंदराभ्याम नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। ओम वासुदेवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम एतद् कर्म प्रधान देवताभ्यो नमः। ओम सिद्ध बुद्ध शक्तदयिताय श्रीमन्महागणाधिपतये नमः। हाथ में पुष्प लेकर के गणेश भगवान का ध्यान। सुमुखश्च एकदन्तश्च कपिलो गजकर्णका धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन। पूजारंभे विवाहे च प्रवेशे निर्गमे तथा शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं अभीप्सितार्थ सिद्ध्यर्थं पूजितो या सुरासुरे। सर्वमांगल मांगल्ये शिवे सर्वार्थ साधिके। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव। लाभस्तेषां जयस्तेषां गुदिस्तेषां पराजया। यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरा। अनन्या जयन्तो मां ये जना पर्युपासते। स्मते सकल कल्याणं भाजनं यत्र जायते। सर्वेश्वरं वकारेषु त्रिभुवनेश्वरा। विश्वेशं माधवं तुण्डिं दण्डवाणीं च भैरवं। वक्रतुण्ड महाकाये सूर्यकोटि समप्रभ। बोलिए सिद्ध बुद्ध शक्त सहिताय श्रीमन महागणाधिपतये नमः। बड़े भाव से गणेश भगवान का, गौरी मैया का, महादेव का ध्यान करेंगे। ओम महादेव का ध्यान करिए। आशुतोष समूहमये निद्रा से मुझे जगा देना। विषय वेदना के विषयों से माया देश छुड़ा देना। रूप सुधा की एक बूंद से जीवन मुक्ति बना देना। दिव्य ज्ञान भंडार युगल चरणों में लगन लगा देना। एक बार इस मन मंदिर में, बार बार इस मन मंदिर में की जय पद संचार हरे। पार्वती पति हर हर शंभो, पाई पाई दातार हरे। बोला पाई पाई। ओम नमः संभवाय नमः, भवाय नमः, शंकराय नमः, शराय नमः, शिवाय च शिवतराय च श्री शिवाय नमः। शंकर भगवान की। बड़े भाव से पूजन प्रारंभ करते हैं। ओम नागेंद्राय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। मंदाकिनी सलिल चंदन चर्चिताय नंदीश्वर प्रमथनाथ पुष्प से, पुष्प से, महेश्वराय मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाय वृंदा सूर्याय दक्षाय भरनाशिकाय। देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं स्तोत्रं या पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। बोल शंकर भगवान की जय। भाव से पावन आरती करेंगे महादेव की। ॐ चन्द्रमामनसो जातको सूर्यो अजायत सूत्रार्वायुष मुखाग्निरजायत। मैं आरती तेरे गाऊं मेरे गणराज बिहारी। मैं आरती तेरे गाऊं मेरे गणराज बिहारी। मेरे गणराज बिहारी, सुन लो अब अर्ज हमारी। मेरे गणराज बिहारी, सुन लो अब अर्ज हमारी। मैं आरती तेरे गाऊं मेरे गणराज बिहारी। मैं आरती तेरी गाऊं मेरे गणराज बिहारी। तुम एक दंत गणराजा, मैं शरण तुम्हारी आया। तुम एक दंत गणराजा, मैं शरण तुम्हारी आया। अब राखो लाज हमारी मेरे गणराज बिहारी। अब राखो लाज हमारी मेरे गणराज बिहारी। तुम रिद्धि सिद्धि के दाता, भक्तों के भाग्य विधाता। तुम रिद्धि सिद्धि के दाता, भक्तों के भाग्य विधाता। मैं आया शरण तुम्हारे मेरे गणराज बिहारी। मैं आया शरण तुम्हारे मेरे गणराज बिहारी। तुम माँ गौरा घर आए और शिव के मन को भाए। तुम माँ गौरा घर आए और शिव के मन को भाए। ओ अब मेरे घर भी आओ मेरे गणराज बिहारी। अब मेरे घर भी आओ मेरे गणराज बिहारी। कोई 56 भोग लगावे, कोई मोदक भोग जिमावे। कोई 56 भोग लगावे, कोई मोदक भोग जिमावे। मैं तो दूर्वा घास चढ़ाऊं मेरे गणराज बिहारी। मैं तो दूर्वा घास चढ़ाऊं मेरे गणराज बिहारी। कर्पूर गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा प्रसन्नं हृदयारविन्दे। भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुः सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। श्री माता। ॐ सेवन्तिकावकुलजं बकपाटलाब्जे बिल्वप्रवाल तुलसी दलमञ्जरी सुमन सुगंधित सुमन ले सुमन शुभक्ति अपार। मेरे प्रभु करो स्वीकार। बोलिए शंकर भगवान की। ॐ गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गुरुवर्तमा। ॐ गं गणपतये स्वाहा। ॐ गं गणपतये स्वाहा। ॐ गं गणपतये स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमानि अधिगच्छन सुसुखाः सुभद्रिकां काम्पीलवासिनीं मा गौरै नमः स्वाहा। गौरी दिव्यै नमः स्वाहा। ॐ तत्त्वायामि ब्रह्मणा वन्दमान सता शास्ते यजमानो हविर्भिः ऐडमानो वरुणे अबोधरसगुं समानायु प्रमोकी वं वरुणाय स्वाहा। वं वरुणाय स्वाहा। वं वरुणाय स्वाहा। गौरी पद्मा सची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा। मातरो लोकमातरा दधि पुष्टि तथा तुष्टि आत्मना कुलदेवता गणेशेनाधिका हेतो वृद्धौ पूजा षोडशमाधिका दिव्ये नमः स्वाहा। श्रीलक्ष्मी तिर्मेधा स्वाहा। प्रज्ञा सरस्वती माङ्गल्य स प्रभूजन्ति सप्तैता कृतमातरा सप्तकृतमातृका दिव्ये नमः स्वाहा। ॐ योगे योगे तपस्तनं वाजे वाजे हवामहे सगायेन्द्रमूर्तये नमः स्वाहा। ओम वास्तोस्पते प्रतियानि स्वांसुवेशो अनिमीवो भवानः यत्वे महे प्रतिधन्नो जगदसन्नो भवति संचतुष्पदे वास्तुपुरुषदेवताभ्यो नमः स्वाहा। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। सीताराम देवताभ्यो नमः स्वाहा। ओम उल्लंघ सिंधु सलिलं सलिलं यासोगमहिनीं जनकात्मजाया आदाय तेनैव ददालङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् हनुमते नमः स्वाहा। ॐ नमो वै चेत्रबालत्वं भूतप्रेतगणेशा पूजां बलिं ग्रहण सौम्य भूत सर्वदा पुत्रान् देहि धनं देहि सर्वकामान् देहि मे आरोग्यं निर्विघ्नं कुरु सर्वदा। क्षेत्रपाल देवताभ्यो नमः स्वाहा। दिव्यराज्य दिव्यमान पावनाग्रि पङ्कजं व्याले अग्रशोधमिन्दुशेखरं कृपाकरं नारदादि योगवृन्दवन्दितं दिगम्बरं कातिकापुरादिनाथ कालभैरवं भजे स्वाहा। ब्रह्मा मुरारे तपुरान्धिकारे भानुसुते भूमसुतो बुधश्च गुरुज शुक्रासन राहु केतवा सर्वे ग्रहा शान्तिकरा भवन्तु। नवग्रहमण्डल देवताभ्यो नमः स्वाहा। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादुसीमतः सुरुचोभेन यावः सपत्न्या उपमा सविष्टः सतस्य योनिं सतस्य विवाह ब्रह्मणे नमः स्वाहा। ॐ इदं विष्णु विचक्रमे त्रिधानि दधे पदं सम्मूढस्वागुंसुरे स्वाहा। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च रुद्राय नमः स्वाहा। ॐ श्रीमन्महागणाधिपतये नमः स्वाहा। ॐ लक्ष्मीनारायणाभ्यो नमः स्वाहा। ॐ उमामहेश्वराभ्यो नमः स्वाहा। ॐ वाणी हिरण्यगर्भाभ्यो नमः स्वाहा। ॐ सचीपुरन्द्राभ्यो नमः स्वाहा। ॐ इष्टदेवताभ्यो नमः स्वाहा। ॐ कुलदेवताभ्यो नमः स्वाहा। ॐ ग्रामदेवताभ्यो नमः स्वाहा। ॐ वासुदेवताभ्यो नमः स्वाहा। ॐ सर्वेभ्यो देवेभ्यो नमः स्वाहा। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा। ॐ एतद् कर्म प्रधान देवताभ्यो नमः स्वाहा। ॐ सिद्ध बुद्ध शक्त सहिताय श्रीमन्महागणाधिपतये नमः स्वाहा। बोलिए शंकर भगवान की। ॐ कर्पूर गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भौं भवानी सहितं नमामि। बोले उमापति महादेव की जय। ओम नमो भगवते महापाशुपदाय अतुल वीर पराक्रमाय त्रिपंचनयनाय नानारूपाय नानाप्रहेरणोद्धताय सर्वलोकभयंकराय सर्वकारसिद्धिं देहि मे स्वाहा। ओम नमो भगवते महापाशुपदाय अतुल वीर पराक्रमाय त्रिपंचनयनाय नानारूपाय नानाप्रहेरणोद्धताय सर्वलोकभयंकराय सर्वकारसिद्धिं देहि मे स्वाहा। ओम नमो भगवते महापाशुपताय अतुल वीर पराक्रमाय त्रिपंचनयनाय नानारूपाय नानाप्रहेरणोद्धताय सर्वलोकभयंकराय सर्वकारसिद्धिं देहि मे स्वाहा। बोलिए शंकर भगवान की। ओम स्त्राय स्वाहा। ओम स्थाणवे स्वाहा। ओम प्रभवे स्वाहा। ओम भीमाय स्वाहा। ओम प्रभराय स्वाहा। ओम वरदाय स्वाहा। ओम वराय स्वाहा। ओम सर्वात्मने स्वाहा। ओम सर्वख्याताय स्वाहा। ओम सर्वस्मय स्वाहा। ओम सर्वकराय स्वाहा। ओम भवाय स्वाहा। ओम जटिने स्वाहा। ओम चर्मणे स्वाहा। ओम शिखंडिने स्वाहा। ओम सर्वांगाय स्वाहा। ओम सर्वभावनाय स्वाहा। ओम हराय स्वाहा। ओम हरिणाक्षाय स्वाहा। ओम प्रभवे स्वाहा। ओम निवृत्ते स्वाहा। ओम नेताय स्वाहा। ओम शाश्वताय स्वाहा। ओम ध्रुवाय स्वाहा। ओम शमशानवासिने स्वाहा। ओम भगवते स्वाहा। ओम खेचराय स्वाहा। ओम गोचराय स्वाहा। ओम तपस्विने स्वाहा। ओम भूतभावनाय स्वाहा। ओम सर्वलोक प्रजापते स्वाहा। ओम महारूपाय स्वाहा। ओम महाकायाय स्वाहा। ओम महायशसे स्वाहा। ओम विश्वरूपाय स्वाहा। ओम पवित्राय स्वाहा। गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदया। भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धु च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। ॐ सुमन सुगंधित सुमन लय सुमन सुभक्ति अपार, पुष्पांजलि अर्पण करो मेरे यज्ञ प्रभु करो स्वीकार। बोलिए यज्ञ नारायण भगवान की, गणेश भगवान की, गौरी मैया की, वरुण देव महाराज की, सच्चे दरबार की, उमापति महादेव की। ओम नमः पार्वती पतये, हर हर महादेव।